पानपि त्वं को वा दैवं निरुन्ध्यात् इति किल कथयन् विश्ववोढाप्यसोढाः जिष्णोर्गर्वं विनेतुं त्वयि मनुजधिया कुण्ठितां चास्य बुद्धिं तत्त्वारूढां विधातुं परमतमपदप्रेक्षणेनेति मन्ये। नष्टा अष्टास्य पुत्राः पुनरपि तव तु पेक्षया कष्टवादः स्पष्टो जातो जनानाम् अथ तदवसरे द्वारकामारपार्थः मैत्र्या तत्रोषितोऽसौ नवमसुतमृतौ विप्रवर्यप्ररोदं श्रुत्वा चक्रे प्रतिज्ञाम् अनुपहृतः सुतः सन्निवेक्ष्ये कृशानुम् माने सत्त्वामपृष्ट्वा द्विजनिलयगतो बाणजालैर्महास्त्रैः रुन्धानः सूतिगेहं पुनरपि सहसा दृष्टनष्टे कुमारे यां यामैन्द्रीं तथान्याः सुरवरनगरीर्विद्यया साध्य सद्याः मोघोद्योगः पतिष्यन् हुतभुजि भवता सस्मितं वारितोऽभूत् सार्धं तेन प्रतीचीं दिशमतिजविना स्यन्दनेनाभियातो लोकालोकं व्यतीतः तिमिरभरमथो चक्रधाम्ना निरुन्धन् चक्रांशो क्लिष्टदृष्टिं स्थितमतविजयं पश्य पश्येति वारां पारे त्वं प्राददर्शः किमपि हि तमसां दूरदूरं पदन्ते तत्रासीनं भुजङ्गाधिप शयनतले दिव्यभूषायुधाध्यैः आवीतं पीतचेलं प्रतिनवजलदश्यामलं श्रीमदङ्गं मूर्तीनामीशितारं परमिह तिसृणाम् एकमर्थं श्रुतीनां त्वामेव त्वं परात्मन् प्रियसखसहितो नेमितक्षेमरूपम् युवां मामेव द्वौ अधिकविवृतान्तर्हिततया विभिन्नौ सन्द्रष्टुं